त्वद्वपूर्णवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुरन्वहं श्रियः मन्मथोन्मतितमानसास्त्रमात्रद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमुप्यहर्मुखे निर्गते भवति दत्तदृष्टयस्पद्गतेन मनसा मृगे क्षणाः वेणुनादमुपकर्ण्य दूरतः तद्विलासकथयाभिरेमरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमाश्रित प्रत्यपूरयत वेणुनालिकां मारबाणधुतकेचरीकुलं निर्विकारपशुपक्षिमण्डलम् द्रावणञ्च दृशदामपि प्रभो तावकं व्रजनि वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवम् तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुः व्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनि केचरीः खगवाहनां पशूनपि निर्विशङ्क भवदङ्गदर्शिनि केचरीः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ता धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुमुक्तरसशेषमेकदा दूरतो बत कृतं दुराशये व्याकुला मुहुरिमासमामुहन् प्रत्यहञ्च पुनरित्तमङ्गनाच्चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नतस्यान्न वा स्यात् तासां स्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि वातालयेश भाग्यं भाग्यं पाहि वातालयेश त्वद्वपूर्णवकलाय